आप सभी का हार्दिक स्वागत है। आज शुरू करेंगे हम ऋकारांतः पुल्लिंगः दात्र शब्दः। तो दात्र शब्द में अंतिम स्वर के रूप में कौन सा स्वर है? अंतिम अक्षर में पहले क्या है? स्वर है या व्यंजन? र। ये स्वर है, व्यंजन नहीं है। इट्स अ वॉवल, नॉट अ कॉन्सोनेंट. सो इट इज अजंत शब्द. And then what type of swara? What swara is this? It is ऋक, र. तो ऋकारांतः पुल्लिंगः, ये दात्र शब्द का लिंग पुल्लिंग है. ऋकारांतः पुल्लिंगः दात्र शब्दः. ओके, तो शुरू करते हैं हम दात्र शब्द को. दाता, दातारौ, दातारः. दातारम, दातारौ, दातृन. मुंह को ना ऐसे अच्छी तरह से खोल के बोलिए. नो, इट विल ऑल्सो बिकम द मसल मेमोरी. दात्रा, दातृभ्याम, दातृभिः. दो बार आपको कहना है फर्स्ट स्पीड में. दात्रे, दातृभ्याम, दातृभ्यः. दातुः, दातृभ्याम, दातृभ्यः. पंचमी विभक्ति. दातुः, दात्रोः, दातॄणां. दातरि, दात्रोः, दातृषु. हे दातः. हे दातारौ. हे दातारः. ओके, तो फर्स्ट स्पीड हो गया है. दो बार आप कह चुके हैं. सेकंड स्पीड. दाता, दातारौ, दातारः. दातारं, दातारौ, दातॄन्. दात्रा, दातृभ्यां, दातृभिः. दात्रे, दातृभ्यां, दातृभ्यः. दातुः, दातृभ्यां, दातृभ्यः. दातुः, दात्रोः, दातॄणां. दातरि, दात्रोः, दातृषु. हे दातः, हे दातारौ, हे दातारः. थर्ड स्पीड. दाता, दातारौ, दातारः. दातारं, दातारौ, दातॄन्. दात्रा, दातृभ्यां, दातृभिः. दात्रे, दातृभ्यां, दातृभ्यः. दातुः, दातृभ्यां, दातृभ्यः. दातुः, दात्रोः, दातॄणां. दातरि, दात्रोः, दातृषु. हे दातः, हे दातारौ, हे दातारः. ओके, नेक्स्ट वन. ऐकारांतः पुल्लिंगः रै शब्दः. बोलिए. ऐकारांतः पुल्लिंगः रै शब्दः. रै एक प्रातिपदिकम है. ये प्रातिपदिकम अजंत शब्द है और ये एकारांतः पुल्लिंगः भी है. ओके, तो शुरू करते हैं. राः, रायौ, रायः. रायं, रायौ, रायः. दो बार रिपीट करना है. राया, राभ्यां, राभिः. राये, राभ्यां, राभ्यः.
रायः राभ्यां राभ्यः रायः रायोः रायां राई रायोः रासु हे राः हे रायौ संबोधना हे राः हे रायौ हे रायः 2 बार। तो एक और बार फर्स्ट स्पीड। राः रायौ रायः 2 बार। रायं रायौ रायः राया राभ्यां राभिः राये राभ्यां राभ्यः रायः राभ्यां राभ्यः रायः रायोः रायां राई रायोः रासु हे राः हे रायौ हे रायः। ओके सेकेंड स्पीड। राः रायौ रायः रायं रायौ रायः राया राभ्यां राभिः राये राभ्यां राभ्यः रायः राभ्यां राभ्यः रायः रायोः रायां राई रायोः रासु हे राः हे रायौ हे रायः। ब्यूटीफुल। तो आइए अब हम थर्ड स्पीड अटेम्प्ट करते हैं। राः रायौ रायः रायं रायौ रायः राया राभ्यां राभिः राये राभ्यां राभ्यः रायः राभ्यां राभ्यः रायः रायोः रायां राई रायोः रासु हे राः हे रायौ हे रायः। ओके अब ऋकारान्तः पुल्लिङ्गः पितृशब्दः दातृशब्दः ऋकारान्तः पुल्लिङ्गः अब पितृशब्दः ऋकारान्तः पुल्लिङ्गः। ओके तो आइए शुरू करते हैं। पिता पितरौ पितरः 2 बार। पितरं पितरौ पितॄन् इसके और दातृ शब्द में जो भिन्नताएं हैं हम देखेंगे। पित्रा पितृभ्यां पितृभिः पित्रे पितृभ्यां पितृभ्यः पितुः पितृभ्यां पितृभ्यः पितुः पित्रोः पितॄणां पितरि पित्रोः पितृषु हे पितः हे पितरौ हे पितरः। एक और बार फर्स्ट स्पीड। पिता पितरौ पितरः तो 2 बार। पितरं पितरौ
पितॄन् पित्रा पितृभ्यां पितृभिः पित्रे पितृभ्यां पितृभ्यः पितुः पितृभ्यां पितृभ्यः पितुः पित्रोः पितॄणां पितरि पित्रोः पितृषु हे पितः हे पितरौ हे पितरः सेकेंड स्पीड पिता पितरौ पितरः पितरं पितरौ पितॄन् एक बारी सेकेंड स्पीड पित्रा पितृभ्यां पितृभिः पित्रे पितृभ्यां पितृभ्यः पितुः पितृभ्यां पितृभ्यः पितुः पित्रोः पितॄणां पितरि पित्रोः पितृषु हे पितः हे पितरौ हे पितरः गलत गलत इशारे दिखा रही हूं मैं प्रथमा विभक्ति द्वितीय तृतीय चतुर्थी पंचमी षष्ठी सप्तमी ठीक है तो थर्ड स्पीड पिता पितरौ पितरः पितरं पितरौ पितॄन् पित्रा पितृभ्यां पितृभिः पित्रे पितृभ्यां पितृभ्यः पितुः पितृभ्यां पितृभ्यः पितुः पित्रोः पितॄणां पितरि पित्रोः पितृषु हे पितः हे पितरौ हे पितरः सुपर इकारान्तः पुल्लिङ्गः कवि शब्दः नेक्स्ट इकारान्तः पुल्लिङ्गः कवि शब्दः शुरू करते हैं आइए कविः कवि कवयः याद है हरिः हरि हरयः वैसे कविः कवि कवयः दोबारा कविं कवि कवीन् कविना कविभ्यां कविभिः कवये कविभ्यां कविभ्यः कवेः कविभ्यां कविभ्यः कवेः कव्योः कवीनां कवौ कव्योः कविषु हे कवे हे कवि हे कवयः दोबारा फर्स्ट स्पीड कविः कवि कवयः कविं कवि कवीन् कविना कविभ्यां कविभिः
कवये कविभ्यां कविभ्यः कवेः कविभ्यां कविभ्यः कवेः कव्योः कवीनां कवौ कव्योः कविषु हे कवे हे कवि हे कवयः सेकंड स्पीड कविः कवि कवयः कविं कवि कवीन् कविना कविभ्यां कविभिः कवये कविभ्यां कविभ्यः कवेः कविभ्यां कविभ्यः कवेः कव्योः कवीनां कवौ कव्योः कविषु हे कवे हे कवि हे कवयः कविः कवि कवयः कविं कवि कवीन् कविना कविभ्यां कविभिः कवये कविभ्यां कविभ्यः सेकंड स्पीड दोबारा कवेः कविभ्यां कविभ्यः कवेः कव्योः कवीनां कवौ कव्योः कविषु हे कवे हे कवि हे कवयः थर्ड स्पीड कविः कवि कवयः कविं कवि कवीन् कविना कविभ्यां कविभिः कवये कविभ्यां कविभ्यः कविभ्यः कवेः कविभ्यां कविभ्यः कवेः कव्योः कवीनां कवौ कव्योः कविषु हे कवे हे कवि हे कवयः इकारान्तः पुल्लिंगः सखी शब्दः। तो देखिए सखी इज एक्चुअली पुल्लिंग शब्दम, कवि पुल्लिंग शब्दम, कवि हम जानते हैं पोएट, सखी फ्रेंड। तो फ्रेंड के लिए हम क्या कहते हैं, सखा कहते हैं ना। इट इज एक्चुअली प्रथमा विभक्ति एक वचनम। व्हाट इज द प्रातिपदिकम ऑफ सखा, सखी। ओके, सखा सखायौ सखायः इज अ वेरी इंपॉर्टेंट शब्द रूपम। ध्यान देकर उच्च स्वर में कहिए, ठीक है। तो जितना ध्यान देके उच्च स्वर में आप कहेंगे ना, उतना अंदर जाएगा आपके दिमाग में, ठीक है। सखा सखायौ सखायः, सखायं सखायौ सखीन। It is quite different. It is not the usual ikarant of pullingah. It is not ikarant of pullingah hari shabdah. It is not ikarant of pullingah kavi shabdah. It is different. Sakha sakhya sakhibhyam sakhibhihi, दो बार। सख्ये सखिभ्याम सखिभ्यः, सख्युः सखिभ्याम सखिभ्यः, सख्युः सख्योः सखीनां, सख्यौ सख्योः सखिषु। हे सखे हे सखायौ हे सखायः। दोबारा, सखा सखायौ सखायः, दो बार। सखायं
सखायौ सखीन् सख्या सखिभ्यां सखिभिः सख्ये सखिभ्यां सखिभ्यः सख्युः सखिभ्यां सखिभ्यः सख्युः सख्योः सखीनां सख्यौ सख्योः सखिषु हे सखे हे सखायौ हे सखायः ओके तो सेकंड स्पीड सखा सखायौ सखायः सखायं सखायौ सखीन् सख्या सखिभ्यां सखिभिः सख्ये सखिभ्यां सखिभ्यः सख्युः सखिभ्यां सखिभ्यः सख्युः सख्योः सखीनां सख्यौ सख्योः सखिषु हे सखे हे सखायौ हे सखायः ओके थर्ड स्पीड सखा सखायौ सखायः सखायं सखायौ सखीन् सख्या सखिभ्यां सखिभिः सख्ये सखिभ्यां सखिभ्यः सख्युः सखिभ्यां सखिभ्यः सख्युः सख्योः सखीनां सख्यौ सख्योः सखिषु हे सखे हे सखायौ हे सखायः ओके तो हम शुरू करेंगे उकारांतः पुल्लिंगः शंभु शब्दः इट इज जस्ट लाइक उकारांतः पुल्लिंगः गुरु शब्दः तो शंभु मतलब शिव शंकर शंभु अजंत है उकारांत भी है क्या शुरू करेंगे शंभुः शंभू शंभवः शंभुं शंभू शंभून् शंभुना शंभुभ्यां शंभुभिः शंभवे शंभुभ्यां शंभुभ्यः दो बार शंभोः शंभुभ्यां शंभुभ्यः शंभोः शंभोः शंभूनां शंभोः शंभोः शंभुषु शंभौ शंभौ शंभोः शंभुषु हे शंभो हे शंभू हे शंभवः फर्स्ट स्पीड सेकेंड टाइम शंभुः शंभू शंभवः शंभुं शंभू शंभून् शंभुना शंभुभ्यां शंभुभिः शंभवे शंभुभ्यां शंभुभ्यः
शम्भोः शम्भुभ्यां शम्भुभ्यः शम्भोः शम्भोः शम्भूनां शम्भौ शम्भोः शम्भुषु हे शम्भो हे शम्भू हे शम्भवः सेकेंड स्पीड शम्भुः शम्भु शम्भवः शम्भुं शम्भु शम्भून् शम्भुना शम्भुभ्यां शम्भुभिः शम्भवे शम्भुभ्यां शम्भुभ्यः शम्भोः शम्भुभ्यां शम्भुभ्यः शम्भोः शम्भोः शम्भूनां शम्भौ शम्भोः शम्भुषु हे शम्भो हे शम्भू हे शम्भवः थर्ड स्पीड शम्भुः शम्भू शम्भवः शम्भुं शम्भु शम्भून् शम्भुना शम्भुभ्यां शम्भुभिः शम्भवे शम्भुभ्यां शम्भुभ्यः शम्भोः शम्भुभ्यां शम्भुभ्यः शम्भोः शम्भुवोः शम्भूनां शम्भौ शम्भुवोः शम्भुषु हे शम्भो हे शम्भु हे शम्भवः ओके अब हम शुरू करेंगे रिविजन ऋकारान्तः पुल्लिङ्गः दातृ शब्दः ओके रिविजन स्टार्ट्स दाता दातारौ दातारः दातारं दातारौ दातॄन् दात्रा दातृभ्यां दातृभिः दात्रे दातृभ्यां दातृभ्यः दातुः दातृभ्यां दातृभ्यः दातुः दात्रोः दातॄणां दातरि दात्रोः दातृषु हे दातः हे दातारौ हे दातारः ऐकारान्तः पुल्लिङ्गः रै शब्दः राह राहा रायौ रायः रायं रायौ रायः राया राभ्यां राभिः राये राभ्यां राभ्यः रायः राभ्यां राभ्यः रायः रायोः रायां रायी रायोः रासु हे राह हे रायौ हे रायः ऋकारान्तः पुल्लिङ्गः पितृशब्दः पिता पितरौ पितरः पितरं पितरौ पितॄन् पित्रा पितृभ्यां पितृभिः पित्रे पितृभ्यां पितृभ्यः पितुः पितृभ्यां पितृभ्यः पितुः पित्रोः पितॄणां पितरि पित्रोः पितृषु हे पितः हे पितरौ हे पितरः इकारान्तः पुल्लिङ्गः कवि शब्दः कविः कवी कवयः कविं कवी कवीन् कविना कविभ्यां कविभिः कवये कविभ्यां कविभ्यः कवेः कविभ्यां कविभ्यः कवेः कव्योः कवीनां कवौ कव्योः कविषु हे कवे हे कवी हे कवयः इकारान्तः पुल्लिङ्गः सखि शब्दः सखा सखायौ सखायः सखायं सखायौ सखीन्
सख्या सखिभ्यां सखिभिः, सख्ये सखिभ्यां सखिभ्यः, सख्युः सखिभ्यां सखिभ्यः, सख्युः सख्योः सखीनां, सख्यौ सख्योः सखिषु, हे सखे हे सखायौ हे सखायः। उकारान्तः पुल्लिङ्गः शम्भु शब्दः, शम्भुः शम्भू शम्भवः, शम्भुं शम्भू शम्भून्, शम्भुना शम्भुभ्यां शम्भुभिः, शम्भवे शम्भुभ्यां शम्भुभ्यः, शम्भोः शम्भुभ्यां शम्भुभ्यः, शम्भोः शम्भवोः शम्भूनां, शम्भौ शम्भुवोः शम्भुषु, हे शम्भो हे शम्भू हे शम्भवः। ओके, तो यहाँ तक हम अपना क्लास रखते हैं। नेक्स्ट क्लास में शुरू करते हैं ओकारान्तः पुल्लिंगः गो शब्दः। ठीक है, तो चलिए विदा लेती हूँ। बार बार प्रैक्टिस कीजिए। नमस्ते।